ॐ गणेशाय नमः। ॐ गणनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ एकदन्ताय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्ननाशनाय नमः। ॐ विनायकाय नमः। ॐ धूम्रकेतवे नमः। ॐ गजाननाय नमः। ॐ भालचन्द्राय नमः। ॐ गजकर्णकाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ सुरपूजिताय नमः। ॐ सिद्धिदायकाय नमः। ॐ भक्तवत्सलाय नमः। ॐ उमापुत्राय नमः। ॐ अग्निवाहनाय नमः। ॐ विघ्नेश्वराय नमः। ॐ विश्वरूपाय नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वविघ्ननिवारकाय नमः। ॐ कृपानिधये नमः। ॐ गणाधिपाय नमः। ॐ सर्वेश्वराय नमः। ॐ पुराणपुरुषाय नमः। ॐ महाकायाय नमः। ॐ महाबलाय नमः। ॐ महावीराय नमः। ॐ महाशक्तये नमः। ॐ महाद्युतये नमः। ॐ अव्ययाय नमः। ॐ सिद्धिप्रदायकाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिदायकाय नमः। ॐ सर्वदुःखहराय नमः। ॐ गजकेसराय नमः। ॐ ध्येयाय नमः। ॐ धैर्यदायकाय नमः। ॐ शान्ताय नमः। ॐ प्रणतार्तिहराय नमः। ॐ नित्याय नमः। ॐ सत्याय नमः। ॐ कृपालवे नमः। ॐ वरप्रदाय नमः। ॐ कामदायकाय नमः। ॐ शुभाय नमः। ॐ मङ्गलप्रदाय नमः। ॐ शिवात्मजाय नमः। ॐ विनुताय नमः। ॐ भव्याय नमः। ॐ भव्यभूषिताय नमः। ॐ कान्ताय नमः। ॐ कान्तिमानाय नमः। ॐ कार्यसिद्धिप्रदायकाय नमः। ॐ विघ्नहर्त्रे नमः। ॐ गणेश्वराय नमः। देवदेवाय नमः। ॐ अमितविक्रमाय नमः। ॐ विशालाय नमः। ॐ विश्वनायकाय नमः। ॐ धनदायकाय नमः। नमः। ॐ आनन्दरूपाय नमः। ॐ आनन्ददायकाय नमः। ॐ ज्ञानदायकाय नमः। ॐ बुद्धिप्रदायकाय नमः। ॐ कान्तिप्रदाय नमः। ॐ वेदवेदाङ्गपारगाय नमः। ॐ भक्तप्रियाय नमः। ॐ दयानिधये नमः। ॐ सर्वोपकारकाय नमः। ॐ शरण्याय नमः। ॐ शुभप्रदाय नमः। ॐ कैलासवासिने नमः। ॐ शिवभक्ताय नमः। ॐ शिवानन्दाय नमः। ॐ शिवप्रियाय नमः। ॐ शिवपूज्याय नमः। ॐ शिवरूपाय नमः। ॐ शिवव्रतपालकाय नमः। ॐ शिवकृपापात्राय नमः। ॐ शिवदत्ताय नमः। ॐ शिववत्सलाय नमः। ॐ शिवानुग्रहकारकाय नमः। ॐ सर्वमङ्गलमूर्तये नमः। ॐ सर्वशुभकारकाय नमः। ॐ सर्वाभीष्टप्रदायकाय नमः। ॐ सर्वभयहराय नमः। ॐ सर्वदोषनिवारकाय नमः। ॐ सर्वकार्यसाधकाय नमः। ॐ सर्वसम्पदाप्रदायकाय नमः। ॐ सर्वविद्याप्रदायकाय नमः। ॐ सर्वसौभाग्यदायकाय नमः। ॐ सर्वरक्षाकारकाय नमः। ॐ सर्वशान्तिप्रदायकाय नमः। ॐ सर्वानन्दप्रदायकाय नमः। ॐ सर्वपापहराय नमः। ॐ सर्वतीर्थस्वरूपाय नमः। ॐ सर्वदेवस्वरूपाय नमः। ॐ सर्वलोकेश्वराय नमः। ॐ सर्वात्मकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ सर्वपूज्याय नमः। ॐ श्रीगणपतये नमः। इति श्रीगणेश अष्टोत्तरशतनामावली सम्पूर्णम्।